वदतु। भूमिवर्गः. I cannot see the first part. न दृश्यते वा? I can see the Shadvarashadharite. ओ किमर्थं किम् अभवत्? एकनिमिषम्। वर्गाः पृथ्वी पुरक्ष्मा हृद्वनौषधि मृगादिभिः नब्रह्मक्षत्रविक्षूद्रैः साङ्गोपाङ्गैरिहोरिताः भोर्भूमिरचरानन्ता रसा विश्वम्भरा स्थिरा धरा धरित्रीधरणी गौणिद्याकाशभिषुधिः सर्वं सहा वसुमती वसुधोति वसुन्धरा गोत्रा गोपृथिवी पृथ्वीक्ष्मावनिर्मेदिनी महीं विपुला गह्वरीधात्री गौरिराकुम्भिनी क्षमां भूतधात्री रत्नगर्भा जगती सागराम्बरा मन्मत्तिका प्रशस्ता मृत्सा मृत्स्ना समृत्तिका पूर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका ऊषवाणोढरोद्भावप्यङ्गलिङ्गौ स्थलं स्थली समानौ मरुदन्मानौ द्वे किला बृहते समे त्रिष्वसो जगति लोको विष्टवं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग् दक्षिणः प्राच्य उदीच्य पश्चिमोत्तरः प्रत्यन्तं लेच्छदेशस्यान्नद्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिर्मध्यं मध्यहिमालयोः निर्विजनपदो देशविषयो तूपवर्तनं दृष्ट्वा गोष्ठा नळप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे। एकनिमिषम्। शाद्बलशादहरिते ध्वजं बाले तु पङ्किलः जलप्रायमनूपं स्यात् पुंसि गच्छस्तथाविधः श्रीशर्करा शर्करिलशर्करा शर्करावती देश एवादिमावेव मुन्नेया सिगतावती देशो नद्यम्बुवृष्ट्यम्बु सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथा क्रमम् सुराग्निदेशे राजन्वान् स्यात् तत्तोऽन्यत्र राजवान् गोष्ठं गोष्ठानकं तत्तु गौष्ठीनं भूतपूर्वकं पर्यन्तभूः परिसरः सेतुरालौ स्त्रियां पुमान् वामूलश्च वामलूश्च वल्मीकं पुन्नपुंसकम्। अत्र पुनः वदति वा? शाद्वलः आरभ्य। वामलूरश्च न न शाद्वलशादः इति। शाद्वलशादहरिते सजम्बाले त्वमङ्किलः जलप्रायमनूपं स्यात् पुंसि गच्छस्थाविदः श्रीशर्करा शर्करिलशर्कर शर्करावती देश एवादिमावेव मुन्नेया सिगतावती देशो नद्यं वृष्ट्यम्बो सम्पन्नव्रीहिपालितः स्यान्नदी मातृको देवमातृकश्च यथा क्रमम् सुराग्निदेशे राजन्वा स्यात् ततो यत्र राजवान् गोष्ठं गोष्ठानकं तत्तु गौष्ठीनं भूतपूर्वकं पर्यन्तभूः परिसरः सेतुराळौ स्त्रियां पुमान् वामलूरश्च नाकुश्च वल्मीकं पुंनपुंसकम् अयनं वर्त्मागार्ध्व पन्थानः पदवीश्रुतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च अतिपन्थाः सुपन्थाश्च सत्पथश्च अर्चिते ध्वनि व्यद्धो दुरद्धो विपथः कदध्वा कापथः समाः अपन्थास्त्वपथं तुल्ये शृङ्गाटक चतुष्पटे प्रान्तरं शून्योध्वा कान्तारं वर्त्मदुर्गमं गव्यूतिस्त्री क्रोशयुगं नल्वश्किश्चुः
चतुश्शतं घण्टापथः संसरणं तत्पुरस्योऽपि निष्करं या वा पृथिव्यो रोदस्यौ या वा भूमि च रोदस्यै दिव पृथिव्यौ गञ्जातु धूमा स्याल्लवणाकरः पुनरेकवारम् अयनं वर्त्मागार्ध्व पन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकापदीति च अतिपन्था सुपन्थाश्च सत्पथश्चार्चिते ध्वनि रध्वो दुरध्वो विपथः कदध्वा कापथः समाः अपन्थास्त्वपथं तुल्ये शृङ्गाटकचतुष्पथे प्रान्तरं दूरशून्योध्वा कान्तारं वर्त्मदुर्गमं गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्टुश्चतुश्शतं घण्टापथ संसरणं तत्पुरस्योपनिष्करं द्या वा पृथिव्यो रोदस्यौ द्या वा भूमि च रोदसी दिवः पृथिव्यौ कञ्जातु रुमा स्याल्लवणाकरः पुनरेकवारम् अयनं वर्त्म किम् असह्य अयनं वर्त्म मार्ग वदतु अयनं वर्त्ममागाध्व पन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च एकपदि अयनं वर्त्ममागाध्व पन्थानः पदवीसृतिः सरणिः पद्धतिः पद्या वर्तन्येकपदीति च पदिपन्था सुपन्थाश्च तत्पदश्चार्चिते ध्वनि यद्वो दुरध्वो विपथः तदध्वा कापथः समाः अपन्थास्त्वपथं तुल्ये शृङ्गाटकचतुष्पदे प्रान्तरं दूरशून्योध्वा कान्तारं वर्त्मदद्गमं गव्यूतिस्त्रीक्रोशयुगं नल्वः किश्चतुश्चतं घण्टापथः तत्र पुनः वदतु गव्यूतिः तत्र गव्यूतिस्त्रीक्रोशयुगं नल्वः किष्टुश्चतुश्शतं घण्टापथः संसरणं तत्पुरस्योपनिष्करं द्या वा पृथिव्यौ रोदस्यौ द्या वा भूमि च रोदसी दिवः पृथिव्यौ गञ्जातु उमा स्याल्लवणाकरः अस्तु शान्तिमन्त्रं वदति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः।